ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं च लभ्यते ॐ कार्तवीर्यार्जुनो <तस्यस्मर्णमात्रेना> कार्त नमः राजबाहूसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवाण् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ओ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ओ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते ॐ कार्तवीर्यार्जुनो नमः राजबाहूसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते